दीप्यस्य जातवेदोपग्निं नृति ममापशुगुश्चमत्यमावः जीवनं च दिशो दिशा ज्वालामेदेन इदं वो ज्योतिः सुज्योतिः ज्योतिप्रज्वालमुहूर्तस्य मुहूर्तोऽस्तु ज्योतिप्रज्वालमुहूर्तकाले सूर्यादीनां नवानां ग्रहाणाम् अत्यन्तातिशयानुकूलता फलसिद्धिरस्तु श्रीराय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्ण परब्रह्मणे नमो नमः देवल्को विहवेश्वस्तु वयन्त्वेन्दानास्तनुवं कुशेम मह्यन्नमन्तां प्रतिशष्टदस्रमाध्यक्षेण पुत्राजे मम देवा विहवे सन्तु सर्व इन्द्रावन्तो मरुतो विष्णुरग्निः मम अन्तरिक्षमरुगोपमस्तु मह्यं पादत्पवतां कामे अस्मिन् मयि देवाद्रविणमायुजन्तां मय्या श्रीरस्तु मयि देवभूतिः देव्या होतारावनिशन्तपूर्वेरिष्टास्याम तनुवासुवीराः मह्यं जयन्तु मम यानि हव्याकूतिः सत्या मनसो मे अस्तु एनो माणिकाङ्कतमच्चनाहं विश्वे देवासो अधिवोचता मे देवी षडुर्वीरणशृणोतु विश्वे देवासैहवीरयद्वौ माहास्महि प्रजयामा तनूभिर्मानदामद्विशते सोमराजन्नो अग्निर्मन्युं प्रतिरुधन् पुरस्तादब्दो गोपाः परिपाहिनस्तु प्रत्यञ्जो इन्दुनिकुतः पुनस्ते महिषां चित्तं प्रबुधा विनेशतु धाता धातॄणां भुवनस्य स्पतिर्देवकुं सवितारा अभिमादिशाहम् इमं यज्ञमश्विनो वा बृहस्पतिर्देवाब्बान्तु यजमानं न्यर्दातु गुरुभ्यजानो महिषः शर्मयुगं सदस्मिन् हवे पुरुहूतः पुरुक्षो सन प्रजाये हर्यस्वमणयेन्द्रमानो रीशोमापराधाः येन सपत्नावते भवन्तीन्द्राग्निभ्यामो वादामहेतान् वसवो रुद्रादित्या उपरिष्णुसं मोग्रं चेत्तारमधिराजमक्रन्नो अर्वाञ्चमिन्द्रममुतो हवामहे योगो जिद्वनिदश्वजिद्यः इमं नो यज्ञं विहवेजुषस्वास्य कुर्मो हरिवो मेदिनन्त्वा यापलिनीर्यापला पुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुंहसः फलं मनोरथ फलं पुत्रपौत्र अभिवृद्धिञ्च इदं ताम्बूलम् ओम देवीं वाचमजनयन्त देवास्तां देवीं वाचं बाबू गुड़ी बच्चा देवीं वाचमजनयन्त देवास्तां विश्वलोकार्कशोवलन्ति सानो मन्दिरेषु मूर्तिन्द्रहानादिर्वागस्मानुदृष्टुदेतु अयं मुहूर्तस्य मुहूर्तोऽस्तु अस्मिन् मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्तातिशयानुकूल्यता फलसिद्धिरस्तु यशिवो नाम रूपाभ्यां या देवी सर्वमंगलं सार्किंचारंటే మీకు దాని అక్షంతలు పొద్దుపొద్దుగా వేస్తుంది यशिवो नाम रूपाभ्यां यशिवो नाम रूपाभ्यां या देवी यशिवो नाम रूपाभ्यां या देवी सर्वमंगला तयोः संस्मरणा कुत्सां सर्वतो जयमंगलम् भागीशाभ्यासुमनः सर्वानामोपनोपवे यन्नस्यादियागोगानि अचित्याव्यक्तरूपाय निर्गुणायुगुणात्मने समस्त जगदाधारमूर्तये ब्रह्मणे नमः शुक्लां भरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपते ते गृहे स्मरामि यत्र योगीश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयो भूति ध्रुवा नीतिर्मतिर्मम अनन्याश्चिन्तयन्तो महायोगिनः पर्युपासते तेषां विद्याभियुक्तानां योगक्षेमं वहाम्यहम् स्मृते सकलकल्याणं बाधनं यत्र जायते पुरुषस्तमजनित्यं प्रजापि शरणं हरिं सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं येषां हृदिस्थो भगवान् मङ्गलायतरं हरिः लाभस्तेषां जयस्तेषां कुतस्तेषां पराभवः येषां इन्दीवरश्यामो हृदयस्थो जनार्दनः आपदामुपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते श्री लक्ष्मी नारायणाभ्यां नमः। सर्वेभ्यो ब्राह्मणेभ्यो महाजनेभ्यो नमो नमः। हस्तौ प्रक्षाल्य आचम्य ओम केशवाय स्वाहा।
కార్యక్రమం త్రివిక్రమ వామన శ్రీధర ఋషికేశ పద్మనాభ దామోదర సంకర్షణ వాసుదేవ ప్రద్యుమ్న అనిరుద్ధ పురుషోత్తమ అధోక్షజ నారసింహ అచ్యుత జనార్దన ఉపేంద్ర హరయే శ్రీకృష్ణాయ నమః శ్రీకృష్ణ పరబ్రహ్మణే నమో నమః. तिष्ठन्तु भूतविन्यासाः एते भूमि मारकाः एतेषाम् अविरोधेन ब्रह्मकर्म समारभे. देवी गायत्री प्राणायामे विनियोगः. ॐ ओमापूर्वदेव सोमृतं ब्रह्मभूतस्तु ममानुतं स मम उपात्त समस्त दुरितक्षय द्वारा श्री परमेश्वर उद्देश्य श्री परमेश्वर प्रीत्यर्थम शुभाभ्याम शुभे शोभने अभ्युदय मुहूर्ते श्री महाविष्णु राज्ञेय प्रवर्त मानस्य अद्य ब्रह्मणः द्वितीय करार्धे श्वेत वराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भरतवर्षे भरतखण्डे वेरोः दक्षिण दिग्भागे श्रीशैलस्य आग्नेय प्रदेशे कृष्ण कावेर्यो मध्य प्रदेशे मम स्वगृहे समस्त देवता ब्राह्मण हरिहर गुरुचरण सन्निधौ अस्मिन् वर्तमानेन व्यावहारिक चान्द्रमानेन प्रभवादि षष्टि संवत्सराणां मध्ये स्वस्तिश्री क्रोधी नाम संवत्सरे उत्तरायणे वसंत ऋतु क्षेत्रमासे शुक्लपक्षे द्वादश्यां वासरः वासरस्तु स्थिरवासरे शुभनक्षत्रे शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायां शुभतिथौ श्रीमान् श्रीमतः गोत्रोद्भवस्य गोत्रोद्भवस्य नक्षत्रस्य नक्षत्रस्य राशि सिंहराशौ जातस्य रमेश बाबू नामधेयस्य यजमानस्य मम अनुकोन्ति धर्मपत्नी समेतस्य षडमी नक्षत्रं पुष्यमी नक्षत्रस्य राशि कर्कटराशौ जातस्य राधा माधवी नामदेवत्याः यजमानस्य मम अनुकोन्ति कुमारस्य श्रवण नक्षत्र जातस्य मकर राशौ जातस्य साई अभिषेक नामधेयस्य रेवती नक्षत्रस्य मीनराशौ जातस्य साई प्रणव नामधेयस्य मम सह कुटुंबस्य क्षेम स्थैर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं मम कुमारस्य आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थं मम कुमारस्य उपनयन महोत्सव समये अल्वेलुवंगा समेत लक्ष्मी वेंकटेश्वर स्वामी देवता उद्देश्य अल्वेलुवंगा समेत लक्ष्मी वेंकटेश्वर स्वामी देवता प्रीत्यर्थं मम इष्ट देवता समेत श्री महागणाधिपति पूजांच करिष्ये. तदंगा कलश आराधनं करिष्ये. तदंगा कलशाराधनं करिष्ये. कलशं गंधपुष्पाक्षतैरभ्यर्च्य कलशे गंधपुष्पाक्षतैरभ्यर्च्य तदंग कलशाराधनं करिष्ये. कलशं गंधपुष्पाक्षतैरभ्यर्च्य
कलशस्य मुखे विष्णुः कंठे रुद्रसमास्मृतः मूले दत्तस्तुतो ब्रह्मा मध्ये मातृगणाः स्मृताः कुक्षोदसागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदे गंगे चैमुने कृष्णे गोदावरी कलशे एषु तावति पवित्रे परिशिच्यते उक्ते ऋग्वेषु वर्तते आपो वायुगुं सर्वं विश्वा भूतान्यापः प्राणावा आपः पशवा आपो नमापो मृतमापः सम्राडापो विराडापः स्वराडापः छन्दागुष्यापो ज्योतिगुष्यापो यजुगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्सुवरापो गंगे चैमुने कृष्णे गोदावरी सरस्वती नर्मदे सिंधु कावेरी जलेऽस्मिन् सन्निधिं कुरु कावेरी तुंगभद्रा च कृष्णवेणी च गौतमी भागीरथी च विख्याता पञ्चगङ्गा प्रकीर्तिताः आयान्तु मम तुल्यक्षेकारकाः कलशोदकेन पूजा द्रव्याणि सम्प्रोक्ष देवं सम्प्रोक्ष आत्मानं च सम्प्रोक्ष देवं सम्प्रोक्ष आत्मानं च सम्प्रोक्ष तदंग प्राण प्रतिष्ठापनं करिष्ये ओम अश्विनी पुनरस्मासु चक्षुपुर प्राणमहनो देहि भोगं जोग पश्येम सूर्यमुच्चरन्तमनुमते मृडयान स्वस्ति अमृतं वै प्राण अमृतमाप प्राणानैवेदास्तानुपक्वैते स्वामिन् सर्वजगन्नाथ यावत् पूजा अवसानकं तावत् त्वं प्रीति भावेन हरिद्रा बिम्बेऽस्मिन् सन्निधिं कुरु महागणाधिपति देवताभ्यो नमः स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु ओम गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानुशृण्वन्नोतिभिस्सिद्धसादनं महागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं मुखे शुद्धातुने समर्पयामि जलं मूर्साल्लिञ्जलनि ओम आपोहिष्ठामि होमस्तानमूर्तिर्दातना महेरणाय चक्षुषे योगशिवतमोरसस्तस्य भाजेति अनः शतीरो मातरः तस्मारङ्गमामोहस्य क्षयाय जन्मता आपो जनेताचनः महागणाधिपतये नमः शुद्धोदकस्नानं समर्पयामि स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि अभिवस्त्राः सुवस्त्रानुशाभिधेन सुतुकाः पूयमानः अभिचन्द्रावर्तवेनो हिरण्याभिश्वान् ऋतुरो दिवसोमा महागणाधिपतये नमः वस्त्रार्थम् अक्षतां समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतेः सहजं प्रोत्साहतु आयुष्यमग्रे प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः महागणाधिपतये नमः यज्ञोपवीतार्थम् अक्षतां समर्पयामि गन्धद्वाराम् गन्धद्वारां दुरादर्शां नित्यपुष्टाङ्करीश्रीं ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रियं महागणाधिपतये नमः श्रीगन्धान् धारयामि आयनेति परायणे दुर्वारोहन्तु विष्णुः अर्धाशुपुण्डरीकानि समुद्रस्य गृहाय मे अलङ्करणार्थाय मे अक्षतां समर्पयामि महागणाधिपतये नमः अलङ्करणार्थाय मे अक्षतां समर्पयामि पुष्पैः पूजयामि ओम सुमुखाय नमः ओम एकदंताय नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम विघ्नराजाय नमः ओम घनाधिपाय नमः ओम धूमकेतवे नमः ओम घनाध्यक्षाय नमः ओम पालचंद्राय नमः ओम घनाध्यक्षाय नमः ओम पालचंद्राय नमः ओम वक्रतुंडाय नमः ओम शूर्पकर्णाय नमः ओम हेरंबाय नमः ओम स्कंदपूर्वजाय नमः ओम वरसिद्धिप्रदायकाय नमः ओम मूषिकवाहनाय नमः ओम ईश्वरपुत्राय नमः ओम पार्वतीपुत्राय नमः ओम श्रीमन्महागणाधिपति देवताभ्यो नमः नानाविध परिमलपत्र पुष्पाक्षतां समर्पयामि ओम गजाननाय नमः ओम गणाध्यक्षाय नमः ओम विघ्नराजाय नमः ओम विनायकाय नमः ओम द्विमातुराय नमः ओम द्विमुखाय नमः ओम प्रमुखाय नमः ओम सुमुखाय नमः ओम कृतने नमः ओम सुप्रदीप्ताय नमः ओम सुकारिते नमः ओम सुराध्यक्षाय नमः ओम सुरारग्धाय नमः ओम महागणपतये नमः ओम महान्याय नमः ओम महाकालाय नमः ओम महाबलाय नमः ओम हेरंबाय नमः ओम लंबचंद्राय नमः ओम हस्रगी नमः ओम महोदराय नमः ओम मत्क
स्वाहा महागणाधिपति देवता ब्रह्म नारिकेल कन्न निवेदन कदली फल गुणोपहार नैवेद्यम समर्पयामि। ऐसा चैतन्य सर्वं प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा ओम परब्रह्मणे नमः। मध्ये मध्ये मूर्सालिं जुबिच्चदिर्गतेमि मध्ये मध्ये अमृतपानीं समर्पयामि। हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि मुखे शुद्ध आचमने समर्पयामि। ताम्बूलं दाकन् पूगी फलैः ताम्बूलं पूगी फलैः नागवल्लीदयर्कं मुक्तार्कं समायुक्तं ताम्बूलं प्रतिगृह्यतां ताम्बूलं समर्पयामि। कर्पूरनीराजनम् ओम हिरण्यपात्रमधो पूर्णं ददाति मदव्योसानेति एकदा ब्रह्मणोपहरति एकदैव यजमान आयुस्तेजो ददाति। महागणाधिपति देवताभ्यो नमः। आनंदकर्पूर नीराजनं दर्शयामि। नीराजनानन्तरं केशुद्धाचमनीयं समर्पयामि। श्रीमद्रमारण गोविंदो हर। महागणाधिपति देवताभ्यो नमः। आनंदकर्पूर नीराजनं दर्शयामि। नीराजनानन्तरं केशुद्धाचमनीयं समर्पयामि। सुमुखस्यैकदन्तस्य कपिलो लिङ्गं तानि तानि प्रदक्षन्ति प्रदक्षिण पदे पदे पापोऽहं पापकर्मः पापात्मभावसमूहः द्राहिमां कृपया देवा शरणागतवत्सला अन्यदा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्षो। महागणाधिपति देवताभ्यो नमः। आत्मप्रदक्षिणनमस्कारान् समर्पयामि। छत्रमाच्छादयामि चामरं विजयामि नृत्यं दर्शयामि गीता श्रावयामि आन्दोलनकुतुकुतुस्तुवेस्तुनं छत्रमाच्छादयामि चामरं विजयामि नृत्यं दर्शयामि गीता श्रावयामि आन्दोलिकामावाहयामि अश्वानारोहयामि गजानारोहयामि समस्त राज्योपचार दैव्योपचार भक्तोपचार शक्तोपचार पूजां समर्पयामि। నీళ్ళు సార్ చేతిలో సార్ నీళ్ళు ఇప్పుడు వేసి అక్షంతలకు వేసేసి ఎస్ఎస్ నిత్యాజనామోక్షవ పూజా క్రియాదిషు న్యూనం సంపూర్ణ తాన్యాతి సద్యో వందే తమోచితం మంత్రహీనం క్రియాహీనం భక్తిహీనం గణాల్ప యత్పూజితం మయాదివా పరిపూర్ణం తతస్తే అనయా జ్ఞానావాహనాది షోడశోపచార పూజ అవసర నైవేద్యాది అవసర నైవేద్య మహాగణాధిపతి దేవతా సుప్రీత సుప్రసన్న ఆవర్తా महागणाधिपति देवताभ्यो नमः। प्रसादं शिरसा गृह्णामि शतमानं भवति शताय पुरुषशतेन्द्रिय आयुष्येन्द्रिय प्रतिष्ठति दीर्घायुष्याभिष्टि संपूर्ण आयुहारोग्य ऐश्वर्याभिष्टि गायत्र्योपदेश सरस्वती देवी कटाक्षनुग्रह फलसिद्धिरस्तु। वसौ वसा उत्तरायण कमलपाक वसा उत्तरायण ఐదు బొట్టు పెట్టింది అంటే నేను బాగా గట్టిగా చేసింది పిండి పిండిగా మెత్తగా కలిపించేస్తే పని చేసా ఇప్పుడు సరే మేడం అంటూనే సరికి సరే అంటే అది అగరబత్తి పడుతుంది అమ్మా అది ఐదు పెట్టేసి अमृतम वै प्राण अमृतमाप प्राणानि वै दास्तानुमोक्ते स्वामिन् सर्वजगन्नाथ यावत् पूजावसानकतावत् भावेन बिम्बेऽस्मिन् सन्निधिं कुरु पीठेऽस्मिन् सन्निधिं कुरु। ओम अलवेल मंगा समेत लक्ष्मी वेंकटेश्वर स्वामी देवताभ्यो नमः। स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिरासनं कुरु। ध्यायामि ध्यानं समर्पयामि अवाहयामि आसनं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि पादयोः पाद्यं समर्पयामि। ఇక్కడ వేసి కొద్దిగా అక్షంతలు వేసి దండం పెట్టుకోండి సార్। ధ్యాయామి ధ్యానం సమర్పయామి అవాహయామి ఆసనం సమర్పయామి హస్తయోః అర్ఘ్యం సమర్పయామి। మూడు సార్లు నీళ్ళు చూపించి వదిలిపెట్టేసేయండి ప్లేట్। హస్తయోః అర్ఘ్యం సమర్పయామి పాదయోః పాద్యం సమర్పయామి ఔపచారిక స్నానం మీరు చల్లుతూ ఉండండి। ఇప్పుడు సూక్త శ్రీ సూక్తం చెప్పాలి చల్లుతూ ఉండండి లైట్గా చదవాలి మళ్ళీ దీపారాధన ముందరికి వచ్చేసి ओम तत्सम योरावृणीमहे गातुं यज्ञ फड़ी पन्नट्ट तत्सम योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जि गातुमेजं शन्नो अस्तु द्विपदे शं चतुष्पदे ओम शांति शांति शान्तिः प्रतिशस्त्रः तमेवं विद्वानमुतयवन्ति नान्यपन्थाय नाय विद्यते यज्ञेन यज्ञमय सन्त देवाः तानि धर्माणि प्रथमान्यासन्नो ते हनाकं महिमानः सजन्ते यत्र पूर्वे साध्या सन्ति देवाः अद्य सम्भूत पृथिवीरसाच्या
विश्वकर्मण समवर्ततादि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तो आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृतः भवति नान्यपन्था विद्यते नाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मणे रुचं ब्राह्मणं जनयन्तः देवाग्रे तदब्रुवन्नो यस्वैवं ब्राह्मणो विद्यातु तस्य देवाः सर्वसे ज्येष्ठदे लक्ष्मी सुमत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनो व्यात्तम् इष्टं मनुषाण अमुं मनुषाण सर्वं मनुषाण तच्छम्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपते देवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु वेशं शन्नो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः हिरण्यतनयां श्रीरङ्गधामेश्वरीं दासीभूत समस्तदेववनितां लोकैकदीपां पुरां श्रीमन्मन्दकटाक्षलब्धविभव ब्रह्मेन्द्र गङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा वराङ्कुशोपाशमुवेतमुद्राङ्करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभान्तरे त्राम्बजेऽहमम्बां जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणी नमोऽस्तुते महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयातु आपोहिष्ठामयोपमस्तानुमूर्तेर्वाप्नो महेरणाय चक्षुषे योगश्वरमोहस्तस्य बाधित्यानः उषतीरो मातरः तस्मारङ्गमामहे सक्षयाय जगदापो जनयताचनः अलवेलमङ्गासमेत लक्ष्मी वेङ्कटेश्वर स्वामी देवताभ्यः पुष्युक्त शुद्धोदकस्नानं समर्पयामि महायज्ञोपवीतं समर्पयामि यज्ञोपवीतं परमं पवित्रं प्रजापतिर्सहजं पुरस्तादु आयुष्यमद्रिं प्रतिमुञ्च शुभ्रं यज्ञोपवीतं बलमस्तु तेजः अलवेलमङ्गासमेत लक्ष्मी वेङ्कटेश्वर स्वामी देवताभ्यो नमः यज्ञोपवीतं समर्पयामि दण्डद्वारां दण्डं चल्लं सर गन्धद्वारां दुरादर्शामि च पुष्टाङ्करीष्णीम् ईश्वरीगुं सर्वभूतानां तामिहोपक्वये श्रियम् अलवेलमङ्गासमेत लक्ष्मी वेङ्कटेश्वर स्वामी देवताभ्यो नमः श्रीगन्धां धारयामि आयनेति परायणे दुर्वारोहो विष्णुनि हरदास पुण्डरीकाणि समुद्रस्य गृहाय मे अलवेलमङ्गासमेत लक्ष्मी वेङ्कटेश्वर स्वामी देवताभ्यो नमः अलङ्करणार्थाय मे अक्षतां समर्पयामि पुष्पैः पूजयामि सर्वे ओम यादवेन्द्राय नमः इच्छयवै प्रियाय नमः धरापतिशाय नमः निर्विकल्पाय नमः निष्कलाय मनन्दकिरे नमः जगत्पालाय त्रिविक्रमाय नमः शिवशुमाराय नमः जगमागतशोभताय नमः शङ्करमाय नमः नीलमेघश्यामतनवे नमः बिल्वपत्रार्चन प्रियाय नमः जगद्व्यापिने नमः जगत्कर्त्रे नमः जगत्साक्षिणे नमः जगत्पते नमः तीर्थप्रदाय नमः श्रीकृष्णवे नमः शारदाय नमः साक्षात् दीपं दर्शयामि अलवेलमङ्गासमेत साक्षात् दीपं दर्शयामि धूपदीपानन्तरं के शुद्धाचमनीयं समर्पयामि निवेदनम् साक्षात् दीपं दर्शयामि धूपदीपानन्तरं के शुद्धाचमनीयं समर्पयामि निवेदनम् मणि जप्ता अमृतोपस्तरमसि स्वाहा अलवेलमङ्गासमेत लक्ष्मी वेङ्कटेश्वर स्वामी देवताभ्यो नमः नारिकेलक निवेदनं कदलीफल आर्द्रमुदक निवेदनं गुडमुदक निवेदनं समर्पयामि नारिकेलक निवेदनं ओम प्राणाय स्वाहा ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम व्यानाय स्वाहा ओम उदानाय स्वाहा ओम समानाय स्वाहा
परब्रह्मणे महवो मध्ये मध्ये अमृतपाणि समर्पयामि हस्तो प्रक्षालयामि ताम्बूलं जगत्सा ताम्बूलं समर्पयामि ताम्बूलं ताकनि दीपलेशकर्पूर नागलेदरेषु मुक्ताजुरसमायुक्तं ताम्बूलं प्रतिगृहीतं ताम्बूलं समर्पयामि कर्पूरनीराजनम् पूर्णंददाति सानिधि एकदा ब्रह्मणोपहरति एकदैव यजमानः विस्तेजो दधाति साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्टिकं राज्य महाराज्यमाधिपत्यं ऐवं समुद्रपर्यन्तायां पृथ्वी समुद्रपर्यन्तायाम् एकराज्य सार्वभौमाय सार्वायुषां सम्राजन्त विराजन्तापि श्रीव्यातनोग्रहे लक्ष्मीराज्यस्यां वेदयामासवं सृजामसि सन्ततश्रीरस्तु समस्तसन्मङ्गलानि भवन्तु नित्यश्रीरस्तु नित्यमङ्गलानि भवन्तु सत्यायेता आशिषः सन्तु दादा पुरस्तात् यमुदा जहारा शक्षप्रविद्वान् प्रतिशतसहस्रासमेव विद्वानमुक्तैव भवति ज्ञानं पन्थायनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वसम्भवं विश्वनारायणं देवम् अक्षरं परमं पदं पुष्पादि विश्वाक्षं विश्वशम्भुवं विश्वनारायणं देवमक्षरं परमं पदं विश्वदम्बरमं नित्यं विश्वनारायणं हरिं विश्वमेवेदं पुरुषस्तात्केषु उपजीवति पतिं विश्वस्यात्मेश्वरं शाश्वतं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणं परः नारायणपरं ब्रह्मतत्त्वं नारायणं परः नारायणपरो ध्याता ध्यानं नारायणं परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिः सर्वं व्याप्य नारायणस्थितः अनन्तमव्ययं कविगुं समुद्रेन्दं विश्वशम्भुवं पद्मकोशप्रतीकाशुकं हृदयञ्चाप्यतोमुखम् अतो निश्चाविदस्यान्तेनाभ्यामुपरितिष्ठति ज्वालामालाकुलं भाति विश्वस्याय सन्निभं तस्यान्ते सुशिरोगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितं तस्य मध्ये महानग्निर्विश्वाच्छिर्विश्वतोमुखः सोग्रो विग्वजन्तिष्ठन्नाहारमजरः कविः तिर्यगोर्ध्वमदस्यायैरस्मयस्तस्य सन्तता सन्तापयति स्वन्देहमापाततलवस्थः तस्य मध्ये वह्निशिखानीयोर्ध्वा व्यवस्थितः नीलतो इदमध्यस्ताद्विज्युल्लेखे भास्वरा जीवारुशुकवत्तन्वी पीताभा स्वच्छरूपमा तस्याशिकाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा शाशिवासः निस्तेन्द्र सोऽक्षरः परमस्वराट् राजाधिराजाय कृतज्ञसाहिने नमो वयं वै श्रवणाय कुर्महे समे कामान् कामकामाय मग्योः कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तःशरदिभूतेषु भायां विश्वभूतिषु त्वं यज्ञस्त्वं वषत्कारस्त्वम् इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः तन्तदापापो ज्योतिरसोऽमृतं ब्रह्मभूर्भुवस्वरो अथैदं विष्णवे चरुर्निर्वपति यज्ञो वै विष्णुः यज्ञेवान्ततः प्रतिष्ठति श्रोत्रजुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठाय स्वाहेति नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो नन्दी प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात्
नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् आञ्जनेयाय विद्महे वायुपुत्राय धीमहि तन्नो हनुमत् प्रचोदयात् महादेवी च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ओम लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूत समस्तदेववनितां लोकैकदीपां पुरां श्रीमन्मन्दकटाक्षलब्धविभो ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां शुद्धलक्ष्मीर्मोक्षलक्ष्मी जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मी च प्रसन्ना मम सर्वदा वराङ्कुशोपासं वेदिमुद्राङ्करैर्वहन्तीं कमलासनस्तां बालार्मकोटिप्रतिभान्तरेत्रां वजेऽहमं जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोऽस्तुते ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मणोऽधिपति ब्रह्मा शिवो मे अस्तु सदा शिवो अलवेल मंगा समेत लक्ष्मी वेंकटेश्वर स्वामी देवताभ्यो नमः आधारं देवो दिव्य सुवर्ण मंत्र पुष्पं समर्पयामि यानि कानि च पापानि धर्मान् दुर्गान् च तानि तानि प्रदक्षन्ति प्रदक्षिण पदे पदे आवोहं पाप कर्मः पाप राहिमां कृपया देवा शरणागतवत्सला तस्मात् कारुण्यभावेन रक्षस्व गंगा समेत लक्ष्मी वेंकटेश्वर स्वामी देवताभ्यो नमः आत्म प्रदक्षिण नमस्कारान् समर्पयामि మీ ముగ్గురు ఒక దగ్గరికి వచ్చేస్తే వాళ్ళ వచ్చేవాళ్ళు ఇస్తా అబ్బాయికే కదా వస్తారు సమర్పయామి यस्यस् विचारनामोक्षतः पूजा क्रियादिषु न्यूनं सम्पूर्णतान्यादि सद्यो वन्दे नमोच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं अनेन पुरुषसूक्त श्रीसूक्त विधानेन लक्ष्मी आयुर्वेद मंगला समेत लक्ष्मी वेंकटेश्वर स्वामी देवता पूजया च लक्ष्मी अष्टोत्तर देवता पूजया च अवसर नैवेद्य महानैवेद्य देवता सुप्रीता सुप्रसन्ना वरदा भवन्तु लक्ष्मी वेंकटेश्वर स्वामी देवता नमः प्रसादं शिरसा ब्रह्मामि सरस्वती देवी का सर्वफल सिद्धि रस्तु వస్త్రాలు ఇచ్చేవాళ్ళు మళ్ళీ ఇస్తాం అది అయిపోతే ఆరు తిప్పిస్తాం వస్త్రాలు రమ్మని చెప్పండి చూడమ్మా తాంబూలం ఇచ్చానా తాంబూలం మనవరకే కదా అదే సార్ మిత్రావరణాసజేతి మీ మేనమామ గారు మీ యొక్క నాంది లక్ష్మీ వెంకటేశ్వర స్వామి పూజానందు మీ మేనమామ గారు మీ పేరు సూర్య వెంకట రామ్మోహన్ గారు మీ యొక్క మేనల్ని ఆశీర్వదించి పట్టు వస్త్రాలు పట్టు వస్త్రద్వయం శతమానం భవతి శతాయుః శతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్టతి దీర్ఘాయుష్యాభివృద్ధి సంపూర్ణ ఆయు ఆరోగ్య ఐశ్వర్యాభివృద్ధిరస్తు తాంబూలం ఇచ్చేసి
दशदेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति युगं वस्त्राणि पीवसावसादे युगो नक्षत्रानन्दमवसर्गाः अवादिरतमन्दतानि विश्वत्तेन मित्रावरुणा सजेते మీ మేనమామనే చెప్తున్నాను రాముని మీ మేనమామ గారు మీ అల్వేల మంగా సమేత లక్ష్మీ వెంకటేశ్వర స్వామి పూజానందు మీ యొక్క మేనల్లుడిని ఆశీర్వదించి పట్టు వస్త్రద్వయం శతమానం భవతి శతాయు పురుష శతేంద్రియ ఆయుష్యేవేంద్రియ తీసుకున్నారు శతాయు పురుష శతేంద్రియ ఆయుష్యేవేంద్రియే ప్రతిష్ఠతి దీర్ఘాయుష్యాభివృద్ధి సంపూర్ణ ఆయు ఆరోగ్య ఐశ్వర్యాభివృద్ధిరస్తు సరస్వతీ దేవి కటాక్ష అనుగ్రహ ఫల సిద్ధిరస్తు మీకు డబ్బులు ఇచ్చింది కలెక్షన్ స్టార్ట్ అయింది వాడు మగవాళ్ళ వరకు వచ్చేస్తే ఆశీర్వచనం యో వైతాం బ్రహ్మణో వేద అమృతేనాం సాం यो वैतां ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्मच ब्रह्माचा आयुकीर्तिं प्रजान्तुः भागदेनैवैनं प्रणयति ब्राह्मणार्षेयमुद्धरेत् ब्राह्मणो वै सर्वा देवताः सर्वाभिरेवैनं देवताभिरुद्धरति यावतीर्वै देवतास्ताः सर्वा वेदविधिब्राह्मणे वसन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्भ्यो दिवे दिवे नमस्कुर्यान्न श्रीलङ्कीर्ते जेता एव देवता प्रीणाति हर्याप्त्यानन्तराय सर्वस्तोमोदिरात्नोत्तमः सर्वस्याप्ति सर्वस्य सर्वमेव तेनाप्नोति सर्वं जेति शतं जीव शरदो वर्धमानश्च निगमो भवति शतमिति शतं दीर्घमायुर्मरुतयेन वर्धयन्ति शतमेव शतात्मानं भवति शतमनन्तं भवति शतमैश्वर्यं भवति शतमिति शतं दीर्घमायुः अग्ने यशस्विन् यशसे ममर्पयेन्द्रावतीमुपचिति मिहावः अयं मूर्धा परमेष्टि स्वर्चा समानानामुत्तमश्लोको अस्तु पश्यति पुत्रं पश्यति पौत्रं प्रप्रजया पशुभिर्मिथुने जायते यस्येवं विदिशोऽग्निहोत्रं जिह्वति न ऊचेन देवं वेद शतम् ओषधयः सम्पदन्ते वदन्ते सोमेन सह राज्ञा करोति करोति राज्ञा करोति यस्मै करोति करोति राज्ञा राज्ञे निराज्ञा संवासिचामीषा प्रजामायतनं च शतमानं भवति शताय पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति शतमानं भवति शताय पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति दीर्घायुष्याभिवृद्धिरस्तु दीर्घसौमङ्गल्याभिवृद्धिः सम्पूर्ण आयु आरोग्य ऐश्वर्याय ऐश्वर्याभिवृद्धिरस्तु विमानस्य गायत्री देवता उपदेवता अनुग्रह फल सिद्धि संपूर्ण सरस्वती कटाक्ष अनुग्रह फल सिद्धिरस्तु दीर्घसौमङ्गल्याभिवृद्धिरस्तु लक्ष्मी अल्वेल मंगा समेत लक्ष्मी वेंकटेश्वर स्वामी देवता कटाक्ष अनुग्रह फल सिद्धिरस्तु
ఒక చెత్త చాలండి అంతే వీళ్ళకి మాత్రం 2 చెత్త అంతే అంతే అమ్మ. అంతేనండి అంతే అంతే అక్కడ చూడయ్యా ఒకసారి అక్షంతలు పట్టాలి 3 సార్లు అంటే నాన్న కొంచెం ఉండయ్యా మా హారిక పట్టుకుంటారు అమ్మమ్మ గారు నువ్వు కూడా వాడికి వాడికి ఒక్కడే అద్దుతారు అది అడ్రస్ ఇంటి వచ్చేది కళ్ళకి కాదమ్మా కళ్ళకి తల చూపిస్తుంటే అంటే ఇంకా చుట్టూ పెంచమని మొదట మీరు కూడా ఇచ్చేది ఒకటి పట్టుకుంటారా ఇప్పుడు అక్షం ఇక్కడ చాలు ఇక్కడ చాలు అంతే చాలు. వచ్చేసారు కానీ కానీ అంటే అంటే ఆర్టిస్ట్ వాళ్ళు అక్కడ అంటారు పెద్దవాళ్ళు అమ్మాయి నేనే వంగుతా నేనే వంగుతా వెనకాల చూసుకోండి మీకు ఉండదండి అన్నట్టు వాళ్ళు ఒకసారి అక్షంతలు కూడా అక్కడ చేయండి నెక్స్ట్ ఇయర్ నీకు వాడికి తీసుకుంటాను చేసేయండి ఇదిగోనమ్మా, ఉంటుంది. నాకు భయం పువ్వు పట్ల. డబ్బులు చెక్క చెట్ల పోసే బయట కూర్చుండేది మీ ఇష్టం మీ డ్రెస్ మీరు తీసుకోవాలి ఫ్రీ ఇంకా మీకు మా ఇంటికి వెళ్ళొచ్చు మేము మా బస్ వాడు కొంచెం ముసలివాడు వచ్చాడు వయసు వయసు వాడు అక్కడ 10 ఇంటికి రావాల్సిన